ॐ सिंहाय नमः ॐ महासिंहाय नमः ॐ दिव्यसिंहाय नमः ॐ महाबलाय नमः ॐ उग्रसिंहाय नमः ॐ महादेवाय नमः ॐ स्तम्भजाय नमः ॐ उग्रलोचनाय नमः ॐ रौद्राय नमः ॐ सर्वाद्भुताय नमः ॐ श्रीमते नमः ॐ योगानन्दाय नमः ॐ त्रिविक्रमाय नमः ॐ हरये नमः ॐ कोलाहलाय नमः ॐ चक्रिणे नमः ॐ विजयिने नमः ॐ जयवर्धनाय नमः ॐ पञ्चाननाय नमः ॐ परब्रह्मणे नमः ॐ अघोराय नमः ॐ ोरविक्रमाय नमः ॐ ज्वालन्मुखाय नमः ॐ ज्वालामालिने नमः ॐ महाज्वालाय नमः ॐ महाप्रभवे नमः ॐ निटलाक्षाय नमः ॐ सहस्राक्षाय नमः ॐ दुर्निरीक्षाय नमः ॐ प्रतापनाय नमः ओं महादंश्रायुधाय नमः ज्ञाय नमः वों चण्डकोपाय नमः वों सदाशिवाय नमः ॐ हिरण्यकसिपुध्वंसिने नमः ओं दैत्यदानवभञ्जनाय नमः ओं गुणभद्राय नमः ओं महाभद्राय नमः ओं बलभद्राय नमः ओं सुभद्रकाय नमः ओं करालाय नमः ॐ विकरालाय नमः ॐ विकर्त्रे नमः ॐ सर्वकर्तृकाय नमः ॐ सिंसुमाराय नमः ॐ त्रिलोकात्मने नमः ॐ ईशाय नमः ॐ सर्वेश्वराय नमः ॐ विभवे नमः ॐ भैरवाडम्बराय नमः ॐ दिव्याय नमः ॐ अच्युताय नमः ॐ कविमाधवाय नमः ॐ अधोक्षजाय नमः ॐ अक्षराय नमः ॐ सर्वाय नमः ॐ वनमालिने नमः ॐ वरप्रदाय नमः ॐ विश्वम्बराय नमः ॐ अद्भुताय नमः ॐ भव्याय नमः ॐ श्रीविष्णवे नमः ॐ पुरुषोत्तमाय नमः ॐ अनगास्त्राय नमः ॐ नकास्त्राय नमः ओं सूर्यज्योतिषे नमः ओं सुरेश्वराय नमः ओं सहस्रबाहवे नमः ओं सर्वज्ञाय नमः ओं सर्वसिद्धिप्रदायकाय नमः वों वज्रदंश्राय नमः वों वज्रनकाय नमः ओं महानन्दाय नमः ओं परन्तपाय नमः ॐ सर्वमन्त्रैकरूपाय नमः ॐ सर्वयन्त्रविदारणाय नमः ॐ सर्वतन्त्रात्मकाय नमः वों अव्यक्ताय नमः वं सुव्यक्ताय नमः वों भक्तवत्सलाय नमः वों वैशाखशुक्लभूतोत्थाय नमः वों शरणागतवत्सलाय नमः वों उदारकीर्तये नमः ओं पुण्यात्मने नमः ओं महात्मने नमः ॐ चन्द्रविक्रमाय नमः ॐ वेदत्रयप्रपूज्याय नमः ॐ भगवते नमः ॐ परमेश्वराय नमः ॐ श्रीवत्साङ्काय नमः ॐ श्रीनिवासाय नमः ॐ जगद्व्यापिने नमः ॐ जगन्मयाय नमः ॐ जगत्पालाय नमः ॐ जगन्नादाय नमः ॐ महाकायाय नमः ॐ द्विरूपभृते नमः ॐ परमात्मने नमः ॐ परस्मै ज्योतिषे नमः ॐ निर्गुणाय नमः ॐ नृकेसरिणे नमः ॐ परतत्त्वाय नमः ॐ परस्मै दाम्ने नमः ओं सच्चिदानन्दविग्रहाय नमः ओं लक्ष्मीनृसिंहाय नमः ॐ सर्वात्मने नमः ॐ धीराय नमः ॐ प्रह्लादपालकाय नमः